श्रीमङ्गलचण्डिका स्तोत्रम्। रक्ष रक्ष जगन्माता देवी मङ्गलचण्डिके, हारिके विपदां हर्ष मङ्गलकारिके, हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके, शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके, मङ्गलमङ्गलदक्षे च सर्वमङ्गलमाङ्गल्ये, सदा मङ्गलदे देवी सर्वेषां मङ्गलालये, पूज्ये मङ्गलवारे च मङ्गलाभीष्टदेवते, पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततिं, मङ्गलाधीष्टदा देवी मङ्गलाम्नां च मङ्गले, संसारमङ्गलाधारे मोक्षमङ्गलदायिनी, सारे च मङ्गलाधारे पारे च सर्वकर्मणा, प्रतिमङ्गलवारे च पूज्य मङ्गलदे शुभे। इति श्रीमङ्गलचण्डिका स्तोत्रं सम्पूर्णम्।